भक्तामर प्रणत मौलिमणि प्रभाणा बुद्ध्योतकं दलित पाप तमो वितानम् सम्यक् प्रणम्य जिन पादयुगं युगादा वालम्बनं भवजले पततां जनानाम् वालम्बनं भवजले पततां जनानाम्। यः सस्तुतः सकल वाङ्मय तत्त्वबोधा दुद्भूत बुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत् त्रितय चित्त हरैरुदारैः स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम् स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चित पादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुम् मन्यः क इच्छति जनः सहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्र शशाङ्क कान्तान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्त काल पवनोद्धत नाग्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगत शक्तिरपि प्रवृत्त प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रम् नाभीति किं निज शिशो परिपालनार्थं नाभीति किं निज शिशो परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरी कुरुते बलान्मां यत् कोकिलः किल मधो मधुरं विरौति तच्चाम्रचारुकलिका निकरैकहेतु तच्चाम्रचारुकलिका निकरैकहेतु। त्वत्सस्तवेन भवसन्तति सन्निबद्धम् पापं क्षणात् क्षयमुपैति शरीरभाजाम् आक्रान्त लोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वर्मन्धकारम् सूर्यांशु भिन्नमिव शार्वर्मन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेदा मारभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनी दलेषु मुक्ता फलद्युतिमुपैति ननुदबिन्दुः मुक्ता फलद्युतिमुपैति ननुदबिन्दुः। आस्तां तवस्तवनमस्त समस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकाश भाञ्जी पद्माकरेषु जलजानि विकाश भाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्तः। तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति। भूत्याश्रितं य इह नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः। पीत्वा पयः शशिकरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधे रसितुं क इच्छेत्। क्षारं जलं जलनिधे रसितुं क इच्छेत्। यैः शान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत। तावन्त एव खलु तेऽप्यणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्वते सुरनरो रगनेत्रहारी निःशेष निर्जित जगत् त्रितयोपमानं। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डल शशाङ्क कलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टं। कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम्। कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भोधरो दरनिरुद्ध महाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके। सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगत्पूर्वशशाङ्कबिम्बम्। विद्योतय जगत्पूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिनाह्नि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रै कार्यं कियज्जलधरैर्जलभारनम्रै। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरा दिशु नायकेषु। तेजः स्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काच शकले किरणाकुलेऽपि नैवं तु काच शकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्या कश्चिन्मनोहरति नाथ भवान्तरेऽपि कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं त्वदुपमं जननी प्रसूता। सर्वादिशो दधति भानि सहस्ररश्मिं प्राचेव दिग्जनयति स्फुरदंशुजालम् प्राचेव दिग्जनयति स्फुरदंशुजालम्। त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः परस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रय शङ्करत्वात्। धातासि धीर शिव मार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवो दधिशोषणाय तुभ्यं नमो जिनभवो दधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश। दोषैरुपात्त विविधाश्रय जातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोकतरुसंश्रितमुन्मयूख मा भाति रूपममलं भवतो नितान्तम्। स्पष्टोल्लसत् किरणमस्ततमो वितानम् बिम्बं रवेरिव पयोधर पार्श्ववर्ती। बिम्बं रवेरिव पयोधर पार्श्ववर्ती। सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातम्। बिम्बं वियद्विलसदंशुलतावितानम् तुङ्गोदयाद्रिशिरसीव सहस्ररश्मि। तुङ्गोदयाद्रिशिरसीव सहस्ररश्मि। कुन्दावदात चलचामर चारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम्। उद्यच्छशाङ्क शुचिनिर्झरवारिधार मुच्चैस्तटं सुरगिरेरिव शान्तकौम्भम्। मुच्चैस्तटं सुरगिरेरिव शान्तकौम्भम्। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगित भानुकर प्रतापम्। मुक्ताफल प्रकरजाल विवृद्ध शोभम् प्रख्यापय त्रिजगतः परमेश्वरत्वम्। प्रख्यापय त्रिजगतः परमेश्वरत्वम्। गम्भीरताररवपूरित दिग्विभागस् त्रैलोक्यलोकशुभसङ्गम भूतिदक्षः। सद्धर्म राज जय घोषण घोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी। खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी। मन्दार सुन्दर नमेरु सुपारिजात सन्तानकादिकुसुमोत्कर वृष्टिरुद्धा। गन्धोद बिन्दु शुभ मन्द मरुत्प्रपाता दिव्या दिवः पतति ते वचसां ततिर्वा। दिव्या दिवः पतति ते वचसां ततिर्वा। शुम्भत्प्रभावलय भूरि विभाविभोस्ते लोकत्रय द्युतिमतां द्युतिमाक्षिपन्ति। प्रोद्यद्दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सौम्याम्। दीप्त्या जयत्यपि निशामपि सोम सौम्याम्। स्वर्गापवर्ग गम मार्ग विमार्गणिष्ठ सद्धर्म तत्त्व कथनैक पटुस्त्रिलोक्या। दिव्याध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्य। भाषा स्वभाव परिणाम गुणैः प्रयोज्य। उन्निन्द्र हेम नव पङ्कज पुञ्ज कान्ति पर्युल्लसन्नखमयूख शिखाभिरामो। पादौ पदानि तव यत्र जिनेन्द्र दत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति। पद्मानि तत्र विबुधाः परिकल्पयन्ति। इत्थं यथा तव विभूतिरभूजिनेन्द्र। धर्मोपदेशनविधौ न तथा परस्य। यादृक् प्रभादिनकृतः प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकाशिनोऽपि। तादृक् कुतो ग्रहगणस्य विकाशिनोऽपि। श्चोतन्मदा विलविलोलकपोलमूला मत्तभ्रमद्भ्रमरनाद विवृद्धकोपम् ऐरावताभुमिभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। भिन्नेभ कुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफल प्रकरभूषित भूमिभागः बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचल संश्रितं ते। नाक्रामति क्रमयुगाचल संश्रितं ते। कल्पान्तकाल पवनोद्धत वह्नि कल्पम् दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गम् विश्वं जिघस्सुमिव सम्मुखमापतन्तम् त्वन्नाम कीर्तनजलं शमयत्यशेषम्। त्वन्नाम कीर्तनजलं शमयत्यशेषम्। रक्ते क्षणं समदकोकिलकण्ठनीलम् क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्कस्त्वन्नाम नागदमनि हृदयस्य पुंसः। त्वन्नाम नागदमनि हृदयस्य पुंसः। वल्ग तुरङ्ग गज गर्जित भीमनाद माजौ बलं बलवतामपि भूपतीनाम् उद्यत् दिवाकर मयूख शिखापविद्धम् त्वत्कीर्तनात्तम इवाशुभिदामुपैति। त्वत्कीर्तनात्तम इवाशुभिदामुपैति। कुन्ताग्रभिन्न गज शोणित वारिवाह वेगावतार तरणा दुर्योध भीमे युद्धे जयं विजित दुर्जय जेय पक्षास् त्वत्पाद पङ्कजवना श्रयिणो लभन्ते। त्वत्पाद पङ्कजवना श्रयिणो लभन्ते। अम्भोनिधौ क्षुभित भीषण नक्रचक्र पाठीन पीठ भयदोल्वणवाडवाग्नौ रङ्गत्तरङ्ग शिखरस्थित यान पात्रास् त्रासं विहाय भवतः स्मरणाद् व्रजन्ति। त्रासं विहाय भवतः स्मरणाद् व्रजन्ति। उद्भूत भीषण जलोदर भार भुग्ना शोचां दशा मुपगताश्च्युत जीविताशा त्वत्पाद पङ्कज रजोमृत दिग्ध देहा मर्त्या भवन्ति मकर ध्वज तुल्य रूपा। मर्त्या भवन्ति मकर ध्वज तुल्य रूपा। आपाद कण्ठ मुरु शृङ्खल वेष्टिताङ्गा गाढं। बृहन्निगडकोटि निघृष्ट जङ्घा त्वन्नाम मन्त्रमनिशं मनुजाः स्मरन्त सद्यः स्वयं विगत बन्ध भया भवन्ति। सद्यः स्वयं विगत बन्ध भया भवन्ति। मत्तद्विपेन्द्र मृगराज दवानलाहि संग्राम वारिधि महोदर बन्धनोत्थम् तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्तवमिमं मतिमानधीते। यस्तावकं स्तवमिमं मतिमानधीते। स्तोत्रस्त्रजं तव जिनेन्द्र गुणैर्निबद्धां भक्त्या मया विविधवर्ण विचित्र पुष्पां धत्ते जनो य इह कण्ठगतामजस्रम् तं मानतुङ्गमवशा समुपैति लक्ष्मीः। तं मानतुङ्गमवशा समुपैति लक्ष्मीः। तं मानतुङ्गमवशा समुपैति लक्ष्मीः।